शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञन्तन्धानाः अवधन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यानुषयश्च ये तस्माद्यज्ञात् सर्वभूतः सम्भृतं पृषदाज्यम् पशुगुस्तागुश्चग्रेवायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः रथः सामानि जग्धिरे छन्दागुंसि जग्धिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो जग्धिरे तस्मात् तस्माज्जात अजामयः यत्पुरुषं व्यदधुः कथिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावोरुपाद उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः
तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्ट्रा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमर्चाय ब्राह्मये रचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाना अमुं मनीषाना सर्वं मनीषाना ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वनारायणं देवमक्षरं परमं प्रभुम् विश्वतः परमं नित्यं विश्वनारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरं
ब्रह्मणत्वन्नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगद्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशः प्रतीकाशगं हृदयं चाप्यथोमुखम् अधनिष्ट्यावितस्यान्तु नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीया विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलम्भत्या कोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमदर कविः सन्तापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीरोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद् विद्युल्लेखे बभास्वरा नीवारशोकवर्तन्वीपीताभा स्यात्तनुपमा तस्याः शिखाय मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमः स्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचन् यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सधस्थं विचक्रमाणस्त्रेदोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्यप्त्रेस्थो विष्णो स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमपि बाधो अस्य नरो यत्र देवयवो मदन्ति गुरुक्रमस्य स हि बन्धुरित्था विष्णोः
पदे परमे मध्ववुत्सः प्रतद्विष्णुस्तवते वीर्याय मृगान् भीमः कुचरो गिरिष्ठाः यस्य ऋषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवा वृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्म रजसे पृथिव्या विष्णु देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेष एता क्षेत्राय विष्णुर्मनुषेदसस्यन् ध्रुवासो अस्य कीरयो जनासः उरुक्षितिगुं सुजनिमा चकारा त्रिर्देवः पृथिवीमेष एताम् विचक्रमे सचर्चसम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् तेषगुह्यस्य स्थविरस्य नाम अतो देवा अवन्तु न यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढवस्य भागों सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य योज्यः सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवि चक्षुरतत तद्विप्रासो विभन्यवो जागृवाग् सस्समिन्धते विष्णोर्यत्परमं पदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारमार्द्राम् ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां
तामिहोपह्वये श्रियम् चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसगः कीर्तिश्च मणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्रिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्नुद मे गृहात् गन्धद्वारान्दुराधर्षाम् नित्यपुष्टाङ्करीषिणी ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकोतिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य मयिष्ये श्रयता यशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनी आवासृजन्तस्निग्धानि चिक्लीतव समे गृहे निच देवे मातरं श्रियं वासय मे कुले आर्द्रां यः करिणीं व्यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रबोधङ्गावो दास्यो स्वा विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातः श्रिय आनिरेयाय श्रियं वयो जनितृभ्यो दधाति श्रियं वसाना अमृतत्वमाय भवन्ति सद्या साविता वितद्रौ
श्रिय एवैनं तच्छ्रियमादधाति सन्ततमृतावशत्कृत्यं सन्धत्यै सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थितेऽग्निमन्नादमन्नाद्यायदधे आयङ्गोः प्रश्निरक्रमेदशनन्मातरं पुनः पितरं च प्रयन्सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्याख्यान्महिषः सुवः यत्त्वा क्रुद्धः परोपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुतध्वसे आदित्या विश्वे तद्देवावसवश्च समभरन् मेथिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्याजने सीता समुद्रवती सावित्री हनो देवी मह्यगी महोदरणी महोत्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी वापिनी सुरसरिहा वायुमती जलशयने श्रियन्धाराजा सत्यन्धो परिमेधिनी सोपरिधत्तङ्गाया विष्णुपत्नी महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नी मधुर्या
प्रतीचीमेनागुं हविषा यजामः त्रेधा विष्णुरगाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छृणुते श्रव इत्स्यमाना पुण्यगश्वाक यजमानाय कृण्वते गृणाहि घृतवते सवितराधिपत्ये पयस्वतिरन्तिराशा नो अस्तु ध्रुवादिशां विष्णुपत्यघोरास्येषाना सहसो यामनता बृहस्पतिर्मातरिश्वतव युस्सन्धुवान वाता अभिनो गृणन्तो विष्टम्बो दिवो धरुणः पृथिव्या अस्येषा न जगतो विष्णुपत्नी षण्णो मित्रः शं वरुणः षण्णो भवत्पर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवेद्वक्तारम् ॐ शान्तिः शान्तिः शान्तिः
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो भूत्वा अत्यतिष्ठत्सदाकुलं पुरुष एवेदतो सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽर्जायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवपुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यत्कामत् शासनानशने अभि तस्मात् विराडजारत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् भीष्मशरद्धभिः सप्तास्यासन् परिधयः सप्तसमिधः कृताः देवाय यज्ञं तन्वानाः अवधन् पुरुषं वशं तैयज्ञं परिहि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यान् तस्मात् यज्ञात् सर्वहुतः रजः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एते च भयागतः गावो हयज्ञिरे तस्मात् जाता गावयः यत्पुरुषं व्यददुः यदिभाव्यकल्पयन् यमस्य तो बाहुरूपादावुच्यते ब्राह्मणोऽस्य परमासीत् बाहुराजन्यः कृतः पूर्वतस्य यद्वैश्यः मध्याह्नो श्रोत्रो अजायत मुखादन्तः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योः समवर्तत पद्भ्याम्भोमित्तिसहस्रोत्रात् तथा लोकागुम्भकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदाजहार चक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्थायनाय विद्यते पर्याप्यानन्तरायाय सर्वतोदिराष्ट्रमुत्तममहद्भवति सर्वस्याप्ये सर्वस्य जित्ये सर्वमेव तेना नो सर्वं जयते हरिः ओम्।
జయ రామ రామ రఘుకుల సోమ No.